आइए अब देखते हैं संस्कृत कार्यक्रम सुक्ति सुधा का द्वितीय भाग। स्वागतम अत्र भवताम सर्वेषां एनसीईआरटी पक्षतः संस्कृतस्य प्रत्यक्षे पाठ्यक्रमे। छात्रः, इतः पूर्वं प्रथमे भागे भवद्भिः सुक्ति सुधा इति विषयस्य चतुर्णां श्लोकानां विषये सम्यक् ज्ञानम् अर्जितवन्तः। सम्प्रति अवशिष्ट चतुष्टय श्लोकानां विषये चर्चयिष्यामः। किं भवन्तः प्रस्तुताः? आगच्छन्तु तर्हि अद्य प्रारम्भं कुर्मः। अत्र सुक्ति सुधा इति विषये पञ्चम श्लोके कविः निगदति, कुसुमस्तवक शिव द्वै वृत्तिर्मनस्विनः, सर्वेषां मूर्ध्नीं वा तिष्ठेत विसीर्येत वनेऽथवा। किमस्य अर्थं भवितुमर्हति? यत् कुसुमः स्तवकः इत्युक्ते कुसुमानां स्तवकः इत्यत्र षष्ठी तत्पुरुषसमासः, जिसे आप फूलों की गुच्छा ऐसे बोलते हो। पुष्पगुच्छस्य गति द्वयमेव भवितुमर्हति, तद् देवानां मस्तके तिष्ठेत्। मूर्ध्नि इति शब्दस्य प्रयोगः कृतः अत्र कविना, यस्य अर्थं भवति मस्तके। तर्हि पुष्पगुच्छस्य स्थानं मस्तके भवति अथवा वनभूमौ। वनभूमौ किमर्थं कथ्यते? यतः यस्य पुष्पस्य व्यवहारं वयं न कुर्मः तत् पुष्पं वने विकसति, वने एव नष्टं भवति। अतः पुष्पस्य गतिर्द्वयम् इति कविना उक्तम्। अत्र अस्य श्लोकस्य माध्यमेन कविः वक्तुम् इच्छति यत् यदि वस्तूनां सदुपयोगः व्यक्तित्वस्य यथार्थः उपयोगः न भवति चेत् तत्र तत् नष्टं भवति। जनस्य वृत्तिद्वयं सद्गतिः दुर्गतिः वा इति अर्थः। इत्युक्ते कति जनाः एवं भूताः सन्ति अस्माकं समाजे येषां सद्गतिः भवति, कतिपयानां दुर्गतिः अपि भवति। पुष्पवत्, अवगतं वा? अत्र सन्धियुक्तपदानि कानि सन्ति तस्मिन् विषये चर्चयिष्यामः। कुसुमस्तवकस्यैव, अत्र कुसुमः स्तवकस्य युक्त एव। वृत्तिर्मनस्विनः इत्यत्र वृत्तिः मनस्विनः इति सन्धियुक्तं पदं वर्तते। वनेऽथवा, अस्य यदि सन्धिच्छेदं कुर्मः तर्हि वने अथवा। सुक्तिसुधां भवन्तः पठन्ति, सुक्तिसुधा विषये वयं चर्चयामः। सम्प्रति षष्ठं श्लोकं जानीमः। धनानि जीवितं चैव परार्थे प्रज्ञ उत्सृजेत्, सन्निमितं वरं त्यागो विनाशे नियते सति। अहं भवतां कृते अपरमेकस्य श्लोकस्य अवतारणं करोमि, ध्यानेन शृण्वन्तु। दानं भोगो नाशो स्तिस्रो गतयो भवन्ति वित्तस्य, जो न ददाति न भुङ्क्ते तस्य तृतीया गतिर्भवति। अतीव सुन्दरः श्लोकः, अस्मिन् विषये चर्चयामः। अर्थात् धनस्य गतित्रयं भवति, दानं भोगः नाशः च। यः न ददाति न भुङ्क्ते इत्युक्ते भोगं वा न करोति तस्य तृतीया गतिः भवति, तस्य धनं नष्टं भवति। अतः ये विज्ञजनाः भवन्ति ते परोपकाराय धनस्य सदुपयोगं कुर्वन्ति। श्रेष्ठलक्ष्यस्य कृते धनस्य सदुपयोगः भूयात्। धनस्य सदुपयोगः भवेत् न तु दुरुपयोगः। अत्र सन्धिकार्यं किमस्ति? चैव। चैव यदि अस्य सन्धिविच्छेदं कुर्मः तर्हि च युक्त एव। सन्निमितं सत् निमित्तं, तथैव सप्तम श्लोके अत्र अस्मिन् सुक्तिसुधायां किं निगदति कविः? षड्दोषाः पुरुषेणेह हातव्यः भूतिमिच्छता, निद्रा तन्द्रा भयक्रोधो आलस्यं दीर्घसूत्रताम्। अस्मिन् संसारे पुरुषाणां गुणैः सह दोषाः अपि तिष्ठन्ति एव। ये खलु आत्मनः उन्नतिमिच्छन्ति तैः इमैः दोषाः निवारितव्याः। श्लोकेऽस्मिन् षण्णां दोषानां विषये वर्णितमस्ति। ते यथा निद्रा, तन्द्रा, भय, क्रोध, आलस्यं,
दीर्घसूत्रता च। तत्र निद्रा इत्युक्ते सुसुप्ति अवस्था, इयम् आवश्यकी परन्तु अतिनिद्रा भयंकरी। तन्द्रा इत्यत्य तन् धातोः स्त्रीत्वे तना इति पदं निष्पद्यते, यस्य अर्थं भवति विश्रामः, आराम इति अर्थः। नेहरू महोदयेन उक्तं, भवद्भिः ज्ञायते आराम हाराम हे, अतः इषुपि मानवस्य शत्रुः भवति। पुरुषः सर्वदा निर्भयः भवेत्। कामक्रोधादि षड् रिपूणां मध्ये क्रोधः प्रधानः एव, अतः क्रोधं परित्याज्यः। आलस्यपरायणः जनः जीवने कदापि शान्तिं न लभते, अतः आलस्यः त्यक्तव्यः। तथैव स्वः करिष्यामि स्वः करिष्यामि इति कथयन् कार्यं न करोति जः, तादृशः पुरुषः समाजाय कलङ्कः, तन्नाम दीर्घसूत्रता इति। यः स्वस्य कल्याणं वाञ्छते तेन एते दोषाः परिहर्तव्याः। अत्र सन्धिकार्यं किमस्ति? पुरुषेणेह, पुरुषेण इह, भूतिमिच्छता, अत्र भूतिम् इच्छता। तर्हि आगच्छन्तु सम्प्रति अष्टमश्लोकविषये ज्ञास्यामः। अर्थागमो नित्यमरोगिता च प्रिया च भार्या प्रियवादिनी च वश्यश्च पुत्रोऽर्थकरी च विद्या षड्जीवलोकस्य सुखानि राजन्। अहहह, अतीव सुन्दरः श्लोकः विद्यते। कः पुरुषः सुखी? अस्मिन् संसारे को वा सुखी भवितुं नार्हति, नैच्छति वा? कानि वा सुखानि? अत्रेऽस्मिन् श्लोके वर्णना क्रियते। हे राजन्, यस्य जनस्य हस्तं प्रति सर्वदा धनम् आगच्छति, धनं देव्याः लक्ष्म्याः आगमनं सर्वदा एव भवति, यः सर्वदा रोगशून्यः तिष्ठति, यस्य जनस्य धर्मपत्नी प्रिया च प्रियवादिनी च, पुत्रः यस्य जनस्य अधीनेन सर्वदा एव अध्ययनादि कर्मणि रतः विद्यावान् च, तादृशः जनः सर्वदा सुखी भवति, सुखेन तिष्ठति इति अर्थः। अत्र किमत्र सन्धिकार्यं? नित्यमरोगिता, नित्यम् अरोगिता इति। वश्यश्च, वश्यः च। पुत्रोऽर्थकरी, पुत्रः अर्थकरी चेति। अत्र समासकार्यं किं वर्तते? अर्थागमः इत्युक्ते अर्थस्य आगमः, तत्र षष्ठी तत्पुरुषसमासः। तर्हि अद्य एतावदेव। भवतां सर्वेषां सुखं वाञ्छन् अद्यतनविषयम् अत्रैव विरमामि। भवद्भिः यत् श्रुतं तत् वारं वारम् अध्ययनं कुर्वन्तः सन्तु इति विनिवेदयामि। यतोहि अभ्यासाधार्यते विद्या, अनभ्यासे विषं विद्या। अभ्यासाधार्यते विद्या, अभ्यासात् एव विद्यायाः स्वरूपं ज्ञायते। अभ्यासाधार्यते विद्या, कोपो नेत्रेण गम्यते। यथा कोपः नेत्रात् ज्ञायते, तथैव अभ्यासात् एव विद्यायाः स्वरूपं ज्ञायते। तर्हि छात्रः, अद्यतने पाठे भवद्भिः यद् ज्ञातं, यद् शिक्षितं, तस्मादेव अहं प्रश्नद्वयं प्रष्टुमिच्छामि। एवं तु भवन्तः सर्वं जानन्ति एव, सर्वं तु पठितवन्तः, ज्ञातवन्तः, परन्तु प्रथमः प्रश्नः भवति, पुरुषस्य कति दोषाः भवन्ति वक्तुमर्हन्ति वा? अहं वदामि, पुरुषस्य षड् दोषाः एव भवन्ति। ते के? निद्रा, तन्द्रा, भय, क्रोध, आलस्यं, दीर्घसूत्रता च। भवद्भिः अवगतं वा? पुनः द्वितीयप्रश्नः भवतां कृते, कः पुरुषः सुखी इति कस्मिन् श्लोके निगदितम्? अर्थागमो नित्यमरोगिता च प्रिया च भार्या प्रियवादिनी च वश्यश्च पुत्रोऽर्थकरी च विद्या षड्जीवलोकस्य सुखानि राजन्। अतः अत्रापि षण्णां विषयाणां विषये चर्चित। तर्हि कानि च तानि? भवद्भिः ज्ञातमेव, पुनः अहं वदामि। यः धनवान्, यस्य पत्नी सर्वदा एव प्रिया प्रियवादिनी च, पुत्रः अधीनेन तिष्ठति,
अध्ययनादि कर्मणि रतः जह विद्यावान तादृश जनः एव सर्वदा सुखी भवति। भवद्भिः अवगतं वा? तर्हि एतावत् उक्त्वा अहं विरमामि। धन्यवादः। आज आपने देखा सुक्ति सुधा का द्वितीय भाग। ऐसे ही और बहुत सारे संस्कृत कार्यक्रम हम आपके लिए लेकर आएंगे हमारे अगले अध्याय में। आज के लिए विदाई दीजिए। नमस्कार।